ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अलुक् समासप्रकरणे वयं भवामः। तस्मिंश्च प्रकरणे गतः पाठः अष्टमः पाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः क्रमशः इमे विषयाः पठिताः। तत्र प्रथमतया शयवासवासिष्वकालात् इति सूत्रं पठितं। ततः परं अस्य सूत्रस्य खेशयः खशयः ग्रामे वासः ग्रामवासः ग्रामे वासी ग्रामवासी इति इमानि उदाहरणानि दृष्टानि। ततः तत्रैव एकं वार्तिकमपि पठितम्। अपोयोनियन्मतुषु इति। तस्य च अप्सुयोनिः इति उदाहरणम्, अप्सव्यः इति अपरम् उदाहरणम्, अप्सुमन्तौ आज्यभागौ इति च उदाहरणान्तरं साधितम्। ततः परं सूत्रं पठितं नेन् सिद्धबध्नातिषु च इति। तस्मिन् सूत्रे तस्य सूत्रस्य अपि उदाहरणानि दृष्टानि। नाम अलुक् निषेधविधायनम् इतः आरभ्यते। अतः अलुकः निषेधविधायकम् इदं सूत्रं। तत्र स्थण्डिलशायी साङ्काश्यसिद्धः चक्रबद्धः इति उदाहरणत्रयं क्रमशः अस्य सूत्रस्य अस्माभिः साधितं। ततः परं सूत्रम् आरब्धं वर्तते स्थेचभाषायाम् इति। स्थेचभाषायाम् इत्यस्य सूत्रस्य अस्माभिः पदच्छेदः पदपरिचयः सूत्रार्थश्च इति एतद्विषयद्वयमेव चर्चितं वर्तते। इतः अग्रे अस्माभिः अस्य सूत्रस्य उदाहरणानि अपि च कश्चन सैद्धान्तिकः विचारः यदि अत्र अस्ति तर्हि सः अपि द्रष्टव्यः वर्तते, अथवा प्रत्युदाहरणादिकं यत्किमपि भवतु। नाम एवं तर्हि व्याख्यात्रा अत्र कश्चन विचारः उच्यमानः वर्तते। उदाहरणचर्चा तु न क्रियते। कुतः? यतः उदाहरणे विशेषः तथा न स्यात् इति। अतः कृत्वा नाम विशेषो नाम पूर्वं यथा पूर्वं निषेधादिकं पठितं तद् अत्रापि। सूत्रस्य अर्थः अस्माभिः कः दृष्टः इति चेत् स्थेचभाषायां नाम स्था इति शब्दे परतः तत्र भाषायां नाम लौकिकभाषायां गम्यमानायां सप्तम्याः अलुक् न एवं किल। नेन् सिद्धबध्नातिषु च इत्यस्मात् सूत्रात् तत्र न इत्यस्य निषेधस्य अनुवर्तनं भवति। तत्र च भाषायाम् इत्यनेन लौकिकं संस्कृतम् एव गृह्यते। वैदिकी भाषा वैदिकं संस्कृतम् अत्र न गृह्यते इति तत्र ज्ञातव्यम्। अस्तु, तर्हि भाषायाम् इति पदमादाय प्रत्युदाहरणचर्चा अपि अग्रे करिष्यते। तद्विषये अपि स्पष्टः भविष्यति विषयः। आदौ उदाहरणानि कानि उक्तानि सन्ति अत्र तानि पश्यामः। प्रकृते एकमेव उदाहरणम् उक्तं वर्तते, समस्थः इति। तस्य विग्रहः कथं? नाम कृदन्तप्रक्रिया एव अत्र चिन्तनीया भवति। नाम कृदन्तात् अस्माभिः समासे प्रवेष्टव्यं भवति। अत्र समे तिष्ठति इति विग्रहः उच्यते कृदन्तस्य। तत्र समे इति सप्तम्यन्ते उपपदे तत्र स्था धातुः, स्था वस्तुतः मूलतः धातुः भवति ष्ठा इति। ष्ठा इति गतिनिवृत्त्यर्थकः यः धातुः
तस्मात् धातोः सुपिस्थः इत्यनेन सूत्रेण कप् प्रत्ययः भवति। समीचीनं। का स्थितिः जाता? सम ङी स्था का। ततः एकं सूत्रं भवति आतो लोप इति च इत्यनेन सूत्रेण स्था इत्यत्र विद्यमानः यः आकारः, धातोः यः आकारः, तस्य आकारस्य लोपः भवति। क इति प्रत्ययस्य अ इति शेषः ककारस्य इति संज्ञा भवति। अतः स्थ अ मेलनेन स्था इति जायते। अतः तत्र सम ङी स्था इति स्थितिः लभ्यते। ततः अत्र तदेव गतिकारकोपपदानाम् इत्यादि परिभाषा नियमेन उपपदमतिङ् इति सूत्रद्वारा समासः भवति। प्रातिपदिकसंज्ञा सुब्लुक्, उपपदसमासः भवति, प्रातिपदिकसंज्ञा सुब्लुकः। अत्र सुब्लुक् अत्र अस्माभिः कर्तव्यः वर्तते, परन्तु सुब्लुकः प्रतिषेधः कश्चन अत्र उपतिष्ठते। सः प्रतिषेधः भवति तत्पुरुषे कृतिबहुलम् इति यदस्माभिः पूर्वं पठितं। तत्पुरुषसमासः वर्तते, तत्पुरुषस्य उपपदपुरुषसमासभेदो वर्तते। अत्र च उत्तरपदं स्थ इति कृदन्तत्वं भजते। अतः कुतः यतः क इति कृतप्रत्ययः तत्र कृतः, अतः सप्तम्याः अलुक् अत्र प्राप्तः भवति। परन्तु सः अलुक् नापेक्षितः इति कृत्वा तत्पुरुषे कृतिबहुलम् इति सूत्रमपि प्रबाध्य निषेधस्य निषेधाय तत्र स्थे च भाषायाम् इति सूत्रस्य प्रवृत्तिः भवति। इत्यस्य सूत्रस्य प्रवृत्त्या अलुकः निषेधः क्रियते, नाम लुगेव विधीयते। तर्हि सम इत्यस्मात् विहिता या सप्तमी, तस्याः सप्तम्याः भवत्येव लुकु। अतः सम स्थ इति समस्तात् पदात् सुप्रत्यये सति तत्र सस्यरुत्वे विसर्गे समस्थः इति तत्र सिद्धं भवति रूपम्। समीचीनम्। एवं एवं तर्हि अग्रे भवन्तः इदम् एकमेव रूपम् अत्र सिद्धं वर्तते। तत्र यदि सम नाम समे तिष्ठति इति समस्थाने वयम् अन्यदपि पदं स्वीकर्तुं शक्नुमः। सम इत्येव स्वीकर्तव्यं तत्र इति नास्ति। यतः पूर्वपदं तत्र सम इत्येव भवति इति नास्ति नियमः। गृहे तिष्ठति इति गृहस्थः, गृहे स्थः इति न भवति। एतादृशानि अन्यानि अपि रूपाणि अत्र चिन्तयितुं शक्यन्ते इति कश्चन विचारः उपस्थापितः। भवतु। एषा तु आसीत् उदाहरणस्य चर्चा। इदानीम् अग्रे अस्माभिः अत्र प्रत्युदाहरणचर्चा कर्तव्या वर्तते। प्रत्युदाहरणं दृष्ट्वैव वयं व्याख्याता किं कथयन्नस्ति इति पश्यामः। यतः सः कञ्चन सैद्धान्तिकं विचारं तत्र कथयन्नस्ति। तं विचारं वयं पश्चात् पश्यामः। कं प्रत्युदाहरणम् अत्र प्रत्युदाहरणेपि कं पक्षम् आदाय अत्र प्रत्युदाहरणायापि कं पक्षम् आदाय प्रत्युदाहरणस्य आरम्भं कुर्वन्नस्ति तद् एकवारम् अस्माभिः ग्रन्थकारः द्रष्टव्यः। ग्रन्थकारः कथयन्नस्ति तत्र भाषायां किम् इति। भाषायाम् इत्युक्तं खलु, तत् किमर्थमुच्यते इति पृच्छति। तन्नोच्येत यदि तर्हि का पत्तिः? नाम भाषायां गम्यमानायामेव स्थ इति शब्दे परतः तत्र अलुक् भवति। वेदे तु न। तस्य तर्हि वैदिकम् उदाहरणं किं दत्तम् इति चेत् कृष्णोऽस्याः खरेष्ठः इति। अतः अस्मिन् प्रयोगे एषः वैदिकः प्रयोगः वर्तते। कृष्णोऽस्याः खरेष्ठः इत्यस्मिन् अपि तत्र शब्दे खरेष्ठः इति भवति वैदिकप्रयोगः।
एवं किल। तत्र खरे तिष्ठति इति विग्रहे सति तदेव स्थ इति परतः भवति। अतः तत्र सप्तम्याः अलुकः निषेधः न भवति, परन्तु सप्तम्याः अलुक् प्रवर्तते एव। केन? तत्पुरुषे कृतिबहुलम् इत्यनेन। अन्या सर्वापि प्रक्रिया पूर्ववदेव। अत्र एकः एव विशेषः। खरे इति यदा सप्तम्याः अलुक् न सप्तम्याः अलुक् न भवति, अर्थात् अलुक् एव भवति, अर्थात् लुक् न भवति, तदा खरनि गुणः भवति, खरे स्थ इति भवति। तर्हि खरे इत्यत्र रेफात् परः एकारः लभ्यते। स च एकारः इण् प्रत्याहारे अन्तर्भवति। अतः इण् प्रत्याहारे सत्वात् ततः परतः यः विद्यते स्थ इति, तस्य सकारस्य स्थाने षकारः भवति। एवं किल। तर्हि खरे ष्ठ इति प्रयोगः सिद्धः भवति। समीचीनं। षत्वेन अयं विशेषः अत्र वर्तते। यदि पूर्वमपि सप्तम्याः लुक् न भवति स्म, नाम भाषायामपि, तर्हि तत्रापि रूपं कथं श्रूयेत? समेष्ठः, तत्रापि षत्वं स्यात्। परन्तु न तु अत्र नाम भाषायां न च तत्र सप्तम्याः अलुग् अपेक्षितः, न च तत्र षत्वम् अपेक्षितम्। अतः सप्तम्याः अलुकि सति नाम सप्तम्याः अलुकः निषेधे सति, अतः भाषायां सप्तम्याः अलुकि सति तत्र नाम अलुकः निषेधे सति, नाम लुकि सति एव तत्र न च एत्वं भवति न च षत्वं भवति, समस्थः इत्येव प्रयोगः तत्र भवति। वेदे तु तत्र न भवति। कुतः? भाषायाम् इति पदस्य ग्रहणस्य सामर्थ्यात् भवतु इति एतावान् विषयः अत्र अस्माकं मूलम् आदाय कृतः, मूलमादाय दृष्टः। इदानीं व्याख्याता किमपि कथयन् अस्ति, पश्यन्तु। अनन्तरस्य इति न्यायात्, इति न्यायात् इत्यतः अनन्तरं मम टीकायां नाम मम सम्पादने मम ग्रन्थे पूर्णविरामः दृश्यते। सः पूर्णविरामः अपसारणीयः, सः नास्ति तत्र। अतः अङ्कन्या तत्र कट् कुर्वन्तु। सः पूर्णविरामः नापेक्षितः। कुतः? यतः अग्रे वाक्यं प्रचलत् वर्तते, वाक्यस्य समाप्तिः न जाता वर्तते इतोपि। आं, किं कथयति? अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति परिभाषा अस्माभिः असकृत्पूर्वं श्रुता वर्तते। शब्दाधिकारे एषा परिभाषा पठ्यते चापि पठितापि वर्तते। यदि वयं क्रमेण पठन्तः आगच्छन्तः स्मः तर्हि भवतु। एवं तर्हि अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति न्यायात् तत्पुरुषे कृतिबहुलम् इत्यस्यैव अयं निषेधः। समीचीनं। तत्पुरुषे कृतिबहुलम् इति सूत्रं पश्यन्तु। क्व सः वर्तते, तस्य अष्टाध्याय्यां स्थितिः कुत्र वर्तते इति चेत् तृतीयपादे अस्मिन्, षष्ठाध्यायस्य तृतीयपादे अस्मिन् चतुर्दशं सूत्रं। किं? तत्पुरुषे कृतिबहुलम् इति। इदं तु तावत् किं नेन् सिद्धबध्न नैव एतद् स्थे च भाषायाम् इति सूत्रं तु तावत् 20तमं सूत्रं वर्तते। चतुर्दशं सूत्रं तत्पुरुषे कृतिबहुलं, 20तमं सूत्रं स्थे च भाषायाम् इति। अतः किं कथयति? अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति न्यायात् तत्पुरुषे कृतिबहुलम् इत्यस्य एव अयं निषेधः। कः निषेधः? नाम स्थे च भाषायाम् इति तस्य एव निषेधः वर्तते। अतः एव कुतः इदमुच्यमानमस्ति चेत् तद् कथयति अग्रे। अतः एव अनेकमन्यपदार्थे इति सूत्रभाष्ये
सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इति वार्तिकव्याख्यावसरे अस्माभिः अनेकमन्यपदार्थ इति सूत्रमपि पठितम् अस्ति। सप्तम्युपमानपूर्वोत्तरपदस्योत्तरपदलोपश्च इति वार्तिकमपि पठितं वर्तते। समीचीनम्। इति वार्तिकव्याख्यावसरे कण्ठेस्थः कालः यस्य इति विग्रहे कण्ठेस्थशब्दस्य समासत्वम् अभ्युपगम्य उत्तरपदलोपः उपन्यस्तः सङ्गच्छते इति। समीचीनं। नाम यदा एषः नियमः अत्र अस्माभिः ज्ञायते, कः नियमः? अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति, नाम सः तत्पुरुषे कृतिबहुलम् इत्यस्य एव बाधकः भवति अयं न्यायः अथवा एषा परिभाषा अनन्तरस्य विधिः इत्यादि। न तु अमूर्धमस्तकात् स्वाङ्गादकामे इत्यपि सूत्रं पठितं खलु अस्माभिः। तत्सूत्रमष्टाध्याय्यां कुत्र वर्तते? 12 सूत्रं वर्तते। अतः अष्टाध्यायीक्रमं यदि पश्यामः तर्हि प्रथमतः अमूर्धमस्तकात् स्वाङ्गादकामे इति सूत्रम् आयाति। ततः परं तत्पुरुषे कृतिबहुलम् इति सूत्रम् आयाति। ततः परं तत्र स्थेचभाषायाम् इति सूत्रम् आयाति। समीचीनम्। अतः अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति परिभाषाबलात् स्थेचभाषायाम् इति सूत्रं तत्र तत्पुरुषे कृतिबहुलम् इत्यस्य एव सूत्रस्य बाधकं भवति, न तु तत्र अमूर्धमस्तकात् स्वाङ्गादकामे इत्यस्य बाधकं भवति। तत्र विनिगमकं प्रामाण्यं यच्छन्नस्ति कः? व्याख्याता। पश्यन्तु। इति वार्तिकव्याख्यावसरे कण्ठेस्थः कालः यस्य इति विग्रहे कण्ठेस्थशब्दस्य समासत्वम् अभ्युपगम्य उत्तरपदलोपः उपन्यस्तः सङ्गच्छते। नाम भाष्यकारेण तत्र कण्ठेस्थः कालः कण्ठे कालः इत्यस्मिन् पदे स्थ इत्यस्य पदस्य यः तत्र लोपः उक्तः अमूर्धमस्तकाद् स्वाङ्गादकामे तेन सः लोपः अत्र सङ्गच्छते। यदा तु अग्रे कथयति, यदा तु अमूर्धमस्तकात् इत्यस्य अपि अयं निषेधः स्यात् तर्हि तदसङ्गतिः स्यात्। नाम यदि तु तत्र अमूर्धमस्तकात् स्वाङ्गादकामे इत्यस्यापि बाधकम् इदं सूत्रं स्यात्। किं सूत्रं? स्थेचभाषायां। कुतः? यतः कण्ठेस्थः, तत्रापि उत्तरपदं स्थ इति अस्ति खलु। पूर्वपदे अपि यदि विभागं कुर्मः तर्हि स्थ इति अस्ति। तर्हि स्थे परतः तत्रापि तत्र लुकः प्रवृत्तिः स्यात्। तथा चेत् तर्हि अमूर्धमस्तकात् इत्यस्यापि यदि निषेधः स्यात् एतेन तर्हि अमूर्धमस्तकात् स्वाङ्गादकामे इत्यस्य तत्र प्रवृत्तिरेव न स्यात्। प्रवृत्तिः एव यदि न स्यात् अमूर्धमस्तकात् इत्यस्यापि यदि सूत्रस्य स्थेचभाषायाम् इत्यनेन बाधः कृतः तर्हि भाष्ये उक्तस्य सिद्धान्तस्यापि असङ्गतिः स्यात्। तदेव कथयति। इत्यस्यापि अयं निषेधः स्यात् तर्हि तदसङ्गतिः सङ्गच्छते। तदसङ्गतिः स्यात्, नाम तस्य असङ्गतिः स्यात् भाष्ये उक्तस्य सिद्धान्तस्य। कुतः असङ्गतिः स्यात्? लुक् प्रसङ्गात् इति। नाम तत्र लुक् प्रवर्तेत केन? स्थेचभाषायाम् इत्यनेन। परन्तु तत्र स्थेचभाषायाम् इत्यत्र नाम स्थे परतः तत्र कण्ठे इत्यत्र विद्यमानाया सप्तमी तस्याः सप्तम्याः अलुगेव अपेक्षितः अमूर्धमस्तकात् स्वाङ्गादकामे इत्यनेन। अन्यथा तस्यापि बाधः एतेन सूत्रेण स्यात् स्थेचभाषायां। तर्हि एतेन सूत्रेण तस्याः सप्तम्याः अपि लुक् स्यात्। कण्ठकालः इत्येव प्रयोगः स्यात्। इति प्रयोगः स्यात्। अपेक्षितः कण्ठे कालः इति प्रयोगः न स्यात् इति तत्र उच्यते।
नाम एषः कश्चन विचारः अत्र उपस्थापितः। अतः अत्र अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति परिभाषया अस्माभिः व्यवस्था भवति ज्ञातव्या। सा च परिभाषा अस्माभिः पूर्वम् असकृत् चर्चिता वर्तते, शब्दाधिकारप्रकरणे अपि चर्च्यते इति उक्तमेव। इति एतावान् विषयः एतत् सूत्रगतः भवति स्थेचभाषायाम् इति। भवतु। इदानीं वयम् अग्रिमं सूत्रं प्रति प्रविशामः। एतत् सूत्रगतः विचारः सर्वोऽपि समाप्तः। अग्रिमं सूत्रं भवति षष्ठ्या आक्रोशे इति। तस्य पदपरिचयम् आदौ जानीमः। षष्ठ्या इति वस्तुतः षष्ठ्याः इति वर्तते। तत्र षष्ठीविभक्तेः एकवचनमेव भवति षष्ठ्याः इत्यत्र। षष्ठ्याः इत्यत्र षष्ठ्याः एकवचनमेव अस्ति। आक्रोशे, आक्रोशे इति आक्रोश इति अकारान्तस्य सप्तमीविभक्तेः एकवचनान्तं भवति। अलुगुत्तरपदे इति अनुवर्तते। किञ्च एवं सत्यम्। एकविंशतितमम् इदं सूत्रं वर्तते। विंशतितमं सूत्रं तु स्थेचभाषायां नेन् सिद्धबध्नातिषु इत्यस्मात् निषेधः स्थेचभाषायाम् एतावत्पर्यन्तम् एव। षष्ठ्या आक्रोशे इत्यत्र सः निषेधः नास्ति। कुतः? व्याख्यानात् इति। अस्तु, व्याख्याता किं कथयन्नस्ति तत् पश्यामः। नाम एतेन सूत्रेण नाम अलुग् निषेधविधायकं द्वयमेव सूत्रम् एतावता पठितम् अस्माभिः। नेन् सिद्धबध्नातिषु च इति स्थेचभाषायाम् इति। इदानीं निषेधः नास्ति। इदानीम् अलुकः विधानमेव अस्ति अग्रे षष्ठ्या आक्रोशे इति। किञ्च पूर्वम् उक्तः विषयः उक्तः नाम एतावत्पर्यन्तं सप्तम्याः अलुकः अस्माभिः विषयः पठितः, अपि च सप्तम्याः एव निषेधः पठितः। अधुना षष्ठ्याः विषयः आरब्धः वर्तते। हलदन्तात् सप्तम्याः संज्ञायाम् इत्यनेन सूत्रेण सप्तम्याः एव अलुकः चर्चा एतावता जाता वर्तते। अपि च अलुकः निषेधस्य च सूत्रद्वयम् अस्माभिः पठितं वर्तते। परन्तु सप्तम्याः अलुकः निषेधस्य सूत्रद्वयं पठितम्। इदानीं षष्ठ्याः प्रसङ्गः आरभ्यते। अतः तत्र निषेधः इति नानुवर्तते। अपि च अलुगुत्तरपदे इत्यस्य एव तत्र अधिकारः ज्ञातव्यः। अस्तु, तदेव सूत्रकारः व्याख्याता कथयति। अलुगुत्तरपदे इति शेषः नाम सूत्रस्य अर्थकरणाय अलुगुत्तरपदे इत्येव योजनीयं, तावदेव। नाम षष्ठ्याः अलुक् भवति कदा भवति? उत्तरपदे परतः भवति। यदा उत्तरपदं किमपि परतः भवति तदा। अपि च आक्रोशः यदि गम्यमानः भवति इति। समीचीनम्। आक्रोशः नाम कोपविशेषः यदा गम्यमानः भवति तदा तत्र षष्ठ्याः अलुक् भवति इति। मूले उदाहरणमस्ति। व्याख्यात्र तद् उदाहरणं न चर्चितं। व्याख्याता साक्षात् वार्तिकमेव प्रविशन् अस्ति। वयम् उदाहरणं प्रत्युदाहरणं च दृष्ट्वा अग्रे गच्छामः। उदाहरणं वर्तते चोरस्य कुलम्। आक्रोशः किमुक्तम् एतेन? आक्रोशो निन्दा। एतस्य अर्थम् उक्तवान्। आक्रोशशब्दः निन्दार्थोपि भवति। कोशं यदि पश्येम तत्र स्पष्टः अयं विषयः स्यात्। आक्रोशः निन्दा इति। कोपार्थे अपि अस्ति इति यद् मया उक्तं तस्मिन् विषये अपि सकृत् एकवारं कोशः द्रष्टव्यः। भाषान्तरे तु आक्रोशशब्दः कोपार्थे अपि व्यवह्रियते। उदाहरणाय हिन्दीभाषायाम् आक्रोशशब्दः कोपार्थे व्यवह्रियते। संस्कृतेन अपि अस्ति वा, संस्कृतभाषायामपि अस्ति वा, कोपार्थे अस्ति वा इति एकवारं
कोशाः द्रष्टव्याः स्युः। भवतु, निन्दार्थे तु अस्ति एव इति सद्यः व्याख्याता प्रमाणम्। अस्तु, आम्, तर्हि चौरस्य कुलम् इति साधनीयम् अस्ति अस्माभिः। उदाहरणम् अत्र निन्दा गम्यमाना अस्ति। चौरस्य कुलम् इत्येव लौकिकविग्रहः, चौर ङस् कुलसु इति अलौकिकविग्रहः। षष्ठीसमासप्रकरणे षष्ठीसमासविधायकं सूत्रं पठितम् अस्माभिः प्रसिद्धं। षष्ठी तेन सूत्रेण समासः, प्रातिपदिकसंज्ञा, सुब्लुकः प्राप्तिः। तत्र चोरशब्दात् यः ङस् इति प्रत्ययः विहितः तस्य ङसः लुकः प्राप्तिः जायते, परन्तु सः सुब्लुक् नापेक्षितः। तत्र सुपोधातुप्रातिपदिकयोः इति सूत्रं प्रबाध्य षष्ठ्या आक्रोशे इति निन्दायां गम्यमानायां तत्र षष्ठ्याः अलुक् भवति, सः ङस् तथैव तत्र तिष्ठति। षष्ठ्याः एव खलु अलुक् उक्तः। तत्र कुलशब्दात् यः विहितः सुप्रत्ययः तस्य तु लुक् भवितुम् अर्हति, तत्र क्लेशो नास्ति। अतः चोर इत्यस्मात् ङसि तदेव टाङ्गसिंहसाम्नात्स्याः इत्यनेन सूत्रेण तत्र स्य इति आदेशः रामस्य इति यथा अस्माभिः साधितं शब्दाधिकारे तद्वद् अत्रापि चोरस्य। तर्हि चोरस्य कुलम् इति समग्रमेव एकं पदं भवति इति। तथा समासव्यवहारः दृश्यते। अतः नाम षष्ठ्याः अलुकं विधायापि समासव्यवहारः दृश्यते। अतः एवं तत्र उच्यते। निन्दायां गम्यमानायां नाम कस्यचित् निन्दा हे चोरस्य कुलं तद्, ते निन्द्याः, धूर्ताः, दुष्टाः, तद् कुलस्थाः इति निन्दादिषु एतादृशः समासः। तत्र समासेनैव ज्ञायते ओह् अत्र निन्दा अस्ति इति। आक्रोशे किं प्रत्युदाहरणं कथयति। आक्रोशे किं ब्राह्मणकुलं, नाम यत्र निन्दार्थः गम्यमानः नास्ति तत्र षष्ठ्याः अलुक् न भवति, अपि तु लुगेव भवति। यथा ब्राह्मणस्य कुलम् इत्यत्र समासादिकं सर्वं पूर्ववदेव, परन्तु निन्दार्थः गम्यमानः नास्ति इति कृत्वा तत्र ब्राह्मणकुलम् इत्येव उच्यते। यद्यपि तत्र किं कथयामः इति चेत् चौरस्य कुलम् इत्यत्रापि आक्रोशः अथवा निन्दा विवक्षानुसारं भवितुम् अर्हति। यदि द्वौ चोरौ एव परस्परं वार्तालापं कुरुतः मिथः स्वस्वकुलयोः विषये, तर्हि ते तु परस्परं निन्दनं न करिष्यन्ति, ते तु प्रशंसनमेव करिष्यन्ति। अतः ते तु विभज्य एव एतस्य प्रयोगस्य एतं प्रयोगं वदेयुः। कथं नैव षष्ठ्याः लुकं विधाय एव एतं प्रयोगं ते कुर्युः। कथं चोरकुलम्, एकः चोरः अपरं चोरं कथयेत् भोः मम कुलमपि चोरकुलम् अस्ति, सः अभिमानेन स्वाभिमानेन कथयेत्। कुतः तस्य दृष्टौ आक्रोशः गम्यमानः नास्ति। अतः अपरः अपि कथयति एवं वा, आमां मम कुलमपि चोरकुलमेव अस्ति, सर्वेपि चोराः वर्तन्ते अस्माकं कुले इति। अतः सः तत्र तयोः दृष्टौ तत्र निन्दा गम्यमाना नास्ति इति कृत्वा ते तत्र षष्ठ्याः लुकं कर्तुं शक्नुवन्ति। परन्तु अन्यः कश्चन वदेत् ते धूर्ताः भोः, तेषां समग्रं कुलमेव चोरकुलम् अस्ति, यत्र कुत्रापि गच्छन्ति चौर्यमेव कुर्वन्ति इति क्षन्तव्यः। तेषां धूर्तानां सर्वेषामपि चौरस्य कुलम् अस्ति इति तर्हि सः सप्तम्याः अलुकं विधाय एव वदेत् यदि निन्दा गम्यमाना अस्ति तर्हि। अतः चोरस्य कुलम् इति तत्र निन्दा गम्यते।
एवमेव ब्राह्मणकुलम् इत्यत्रापि यदि ब्राह्मणान् कोऽपि निन्दयितुम् इच्छति अथवा कैश्चित् केवलेन नाम्ना तत्र केवलैः नाम्ना ब्राह्मणैः कुत्सितं कार्यं यदि आचर्यते तर्हि तत्र निन्दां वक्तुं कश्चन लोके वक्तुं शक्नुयात् यत् एतत् ब्राह्मणस्य कुलम् इति नाम षष्ट्याः अलुकं कृत्वा समस्तपदं कथयेत् ब्राह्मणस्य कुलम् इति परन्तु तत्र तथा प्रयोगः न भवन्ति कुतः ब्राह्मणः नाम कः यः अनिन्द्यः भवति अनाक्रोशः यस्य कृते कस्यापि कदापि न भवति तस्य कर्म तथा तपःपूतं तपसा संवलितम् अपि च तस्य त्यागभावः तथा प्रबलः भवति यत् सर्वेपि तस्य प्रशंसनमेव कुर्वन्ति निन्दनं कदापि न कुर्वन्ति भवतु एतत् अयञ्च अत्र प्रत्युदाहरणविचारः भवतां सविधे उक्तः ब्राह्मणकुलमित्यत्र आक्रोशः गम्यमानः नास्ति इति कृत्वा षष्ठ्याः अलुगपि न भवति अर्थात् लुगेव भवति इत्यर्थः समीचीनम् इतः अग्रे वार्तिकम् अस्माभिः पठिष्यते वार्तिकं भवति एवं पठामि वाग्दिक्पश्यद्भ्यो युक्तिदण्डहरेषु इत्यस्ति वार्तिकम् वार्तिकस्य पदच्छेदं पश्यामः वाग्दिक्पश्यद्भ्यः इति एकं पदं भवति पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति युक्तिदण्डहरेषु इति पदं सप्तमी विभक्तेः बहुवचनान्तं भवति तत्र वाग्दिक् पश्यद्भ्यः इत्यस्य विग्रहः एवं ज्ञातव्यः कथमिति चेत् वाक्च दिक्च पश्यच्च वाक् दिक्पश्यन्तः तेभ्यः वाग्दिक्पश्यद्भ्यः एवं रीत्या तत्र विचारः क्रियते युक्तिदण्डहरेषु युक्तिश्च दण्डश्च हरश्च युक्तिदण्डहराः तेषु युक्तिदण्डहरेषु एवं रीत्या अस्य च विग्रहः ज्ञातव्यः उभयत्र इतरेतरयोगद्वन्द्वसमासः भवति आम् कः वार्तिकस्य अर्थः व्याख्याता कथयन् अस्ति पश्यन्तु वाक् दिक् पश्यत् एतेभ्यः परस्याः षष्ठ्याः अलुक् स्यात् इति परन्तु कदा यदा युक्ति दण्ड हर एतेषु क्रमात् उत्तरपदेषु परेषु नाम एते क्रमशः यदा उत्तरपदत्वेन भवति यथासङ्ख्यमनुदेशः समानाम् इति परिभाषाबलात् यथासङ्ख्यनियमः अत्र ज्ञातव्यः नाम प्रथमः वाक् शब्दः पूर्वपदत्वेन यदि तिष्ठति तर्हि अत्र उत्तरपदत्वेन परतः परिगणितेषु शब्देषु प्रथमः युक्तिशब्दः एव भवेत् एवमेव पूर्वपदत्वेन द्वितीयः तत्र वार्तिके पठितः दिक्शब्दः यदि अस्ति तर्हि परतः द्वितीयः दण्डशब्दः एव भवेत् एवमेव वार्तिके परिगणितेषु तृतीयः पश्यत् इति शब्दः पूर्वपदत्वेन व्यवह्रियते तर्हि तस्मात् परतः हर इत्येव उत्तरपदत्वेन भवति इतस्ततः कर्तुं न शक्यते कुतः समसम्बन्धिविधिः तत्र यथासङ्ख्यं बोध्यः इति अस्माभिः यवलपरे यवलावेति वक्तव्यम् इति परिभाषापठनसमये तस्याः परिभाषायाः नियामकं वार्तिकं तत्र पठितं नियामकं सूत्रं तत्र पठितं यथासङ्ख्यमनुदेशः समानां तदत्र स्मारितं तद्भवन्तः जानन्ति तावदेव अस्तु क्रमशः उदाहरणानां सिद्धिं कुर्मः
तत्र उदाहरणं वर्तते वाचो युक्तिः इति। वाचो युक्तिः नाम तत्र वचनस्य प्रामाण्यम् अथवा वचनस्य काचित् युक्तिः वाचो युक्तिः इत्युच्यते। तत्र लौकिकविग्रहः कथं कर्तव्यः वाचः युक्तिः इति। अलौकिकविग्रहः वाच ङस् युक्ति सु इति एवं किल। एवञ्च अत्र तदेव प्रातिपदिकसंज्ञा नाम समासः केन षष्ठीसमासः अस्ति, षष्ठी इत्यनेन समासः। प्रातिपदिकसंज्ञा सुब्लुक् ततः सुब्लुकः प्राप्तिः, परन्तु वाग्दिक्पश्यद्भ्यो युक्तिदण्डहरेषु इत्यनेन वार्तिकेन तत्र सुपः लुक् न भवति, नाम षष्ठ्याः लुक् न भवति, अलुग एव भवति। अतः वाचशब्दात् ङसि तत्र ङसः अस् अवशिष्यते, वाचस् इति स्थितिः जायते। समासे का स्थितिः भवति वाचस् युक्ति इति। ततः स वाचस् इत्यत्र ङस् इत्यस्य यः स वर्तते तस्य स्थाने रुत्वं ससजुषो रुः वाचरु युक्तिः युक्ति इति। ततः तस्य हसि च इत्यनेन उत्वं वाच उ युक्ति। ततः आदगुणः इत्यनेन गुणः वाचो युक्ति। ततः समस्तात् पदात् सुप्रत्ययः सस्य रुत्वे विसर्गे सति वाचो युक्तिः इति प्रयोगः भवति सिद्धः। समीचीनं। ततः वाचो युक्तिः इति सिद्धः। अग्रिमम् उदाहरणं पश्यामः। अग्रिमः शब्दः कः अस्ति दिक् शब्दः। तस्य उदाहरणं किं दत्तं दिशो दण्डः। अत्रापि किमपि नास्ति, पूर्ववदेव समासः दिशः दण्डः इति। नाम तत्र दिशः दण्डः तत्र नाम तत्र कश्चन विशिष्टः अर्थः विवक्षितः भवति। तत्र यस्यां दिशि यः पदार्थविशेषः कश्चन वर्तते तस्य दण्डाकाररूपा स्थितिः अथवा अवस्थितिः अथवा आकृतिः इति तत्र किमपि उच्यते व्याख्यातृभिः। विशेषेण तु तत्र वयं अयं प्रयोगः वाङ्मये यत्र कृतः वर्तते तत्र कः प्रसङ्गः तं प्रसङ्गं दृष्ट्वा अस्य अर्थं वयं कर्तुं शक्नुमः। तत्र लक्षणया अर्थः ग्राह्यः वा अथवा साक्षात् पदानाम् अर्थः शक्त्या ग्राह्यः वा इति तद् वाङ्मये व्यवहृतं प्रयोगं दृष्ट्वा एव वयं निर्णेतुं शक्नुमः। अस्तु, एवं तर्हि दिशो दण्डः प्रातिपदिकसंज्ञा समासः सुब्लुकः प्राप्तिः दिश ङस् दण्डसु इति खलु आसीत्। दण्ड इति शब्दात् परतः सुप्रत्ययस्य तु लुक् भविष्यति, परन्तु दिश इत्यस्मात् यः ङस् अर्थात् षष्ठी या वर्तते तस्याः षष्ठ्याः अलुक् भवति। अतः दिश् अस् दिशस् पूर्वदेव रुत्वम् उत्वं गुणः दिशो दण्ड इति समस्तात् पदात् सुप्रत्ययः सस्य ऋत्वे विसर्गे सति दिशो दण्डः इति प्रयोगः सिद्ध्यति। समीचीनं। ततः परम् अत्र प्रयोगः भवति पश्यतो हरः इति। तत्र लौकिकविग्रहः भवति पश्यतः हरः। तत्र प्रकृते पश्यत् इति शब्दः शत्रुन्तशब्दः भवति, शत्रुप्रत्ययान्तः शब्दः भवति। तत्र पश्यत् इत्यत्र
तदेव दृशधातुः भवति, तस्मात् शत्रुप्रत्ययः भवति। दृशधातोः स्थाने पश्य इति आदेशः भवति पाग्राद्मास्था इत्यनेन पश्य पश्यत् इति सिद्ध्यति। तर्हि पश्यत् इति शब्दात् षष्ठीविभक्तेः एकवचने ङस् प्रत्ययः हर इत्यस्माच्च सुप्रत्ययः। अतः तत्र व्याख्याता कञ्चन विशेषं कथयन्नस्ति। पश्यन्तु, वाचोयुक्तिः इत्यत्रापि कथितवान् शब्दप्रयोगः इत्यर्थः। अस्तु, पठितम् अस्माभिः। दिशोदण्डः इत्यत्र कथयति अधिकरणस्य शेषत्वविवक्षायां षष्ठी। ओहो, दिशिदण्डः। तर्हि तु एतद् अवगन्तव्यं। दिशिदण्डः वस्तुतः तस्य अर्थः कः? दिशिदण्डः इति अर्थः। परन्तु अधिकरणस्य शेषत्वविवक्षायां तत्र षष्ठीविभक्तिः अवगन्तव्या। पठितं खलु अस्माभिः कारकप्रकरणे किं? कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव, षष्ठी इत्यस्मिन् सूत्रे पठितं खलु। अतः तत्सिद्धान्तं पुरस्कृत्य षष्ठी इत्यनेन अधिकरणे षष्ठी एषा। अस्तु, इदानीं पश्यतो हरः इति कथयति। नाम पश्यन्तम् अनादृत्य हरतीत्यर्थः। नाम यः पश्यन् अस्ति अस्मान्, तस्य अनादरं कृत्वा हरणमेव करोति। अत्र षष्ठी चानादरे इत्यनेन सूत्रेण षष्ठीविभक्तिः भवति, एवं खलु। अतः लौकिकविग्रहः कथं? पश्यत् ङस् हर सु। समासः षष्ठी चानादरे नैव, षष्ठी चानादरे इत्यनेन तु षष्ठीविभक्तिः अस्ति। समासः केन वक्तव्यः इति चेत् षष्ठी इत्यनेनैव खलु समासः अपि वक्तव्यः, षष्ठी तत्पुरुषः एव। तर्हि षष्ठी चानादरे इत्यस्य उदाहरणं भवद्भिः पठितम् अस्ति। तत्र रुदतो वा प्राव्राजीत् इति किमपि आसीत्। नाम रुदन्तम् अनादृत्य एव प्रव्रजनं कृतवान् इति। तद्वदेव अत्रापि पश्यतः हरः, नाम पश्यन्तं हरति, पश्यन्तम् अनादृत्य हरति। अतः सुब्लुक् प्राप्तः। सुब्लुकि प्राप्ते सति तत्र वाग्दिक्पश्यद्भ्यो युक्तिदण्डहरेषु इत्यनेन सूत्रेण तत्र किं क्रियते? षष्ठ्याः अलुक् क्रियते। अतः पश्यत् ङसः अस् अवशिष्यते, पश्यत्तस् इति आयाति। ततः उत्तरपदं वर्तते अत्र हर, पश्यत्तस् हर इत्यवस्थायां हसि च इत्यनेन पूर्ववत् सर्वमपि भवति। सर्वापि प्रक्रिया अत्र ज्ञातव्या भवति। सस्य ऋत्वम् उत्वं गुणः पश्यतो हर इति। पश्यतो हर इत्यस्मात् सुप्रत्ययः सस्य ऋत्वविसर्गे सति पश्यतो हरः इति सिद्ध्यति। सुवर्णकारः भवति खलु, तस्य कृते अपि अयं व्यवहारः अस्ति इति केचन व्याख्यातारः कथयन्ति। विशेषेण तु कोशः द्रष्टव्यः। सुवर्णकारः अतीवचतुराः। अस्माभिः किमपि अस्माकम् आभूषणं परिवर्तनीयम् अथवा तस्य काचित् शृङ्खला अथवा किमपि कश्चन भागः भग्नः, तर्हि तस्य सविधे गच्छामः, भोः मम सुवर्णस्य एतां मालाम् अथवा एतत् कङ्कणं किञ्चित् समीकरोतु। तर्हि सः भवतां पुरतः एव, भवन्तः पश्यन्तः सन्ति, तथापि सः किमपि तत्र यन्त्रविशेषेण तस्य समीकरणवेलायामेव सुवर्णभागस्य कञ्चन भागं सः हरति। वयं न जानीमः चापि, तस्य हरणमेव करोति। अस्माकं ज्ञानमेव न भवति, वयं पश्यन्तः भवामः, परन्तु तथापि सः हरति इति तस्य कृते व्यवहारः कैश्चित् व्याख्यातृभिः उच्यमानः वर्तते। कोशे सुवर्णकाराय अयं व्यवहारः एतस्य शब्दस्य प्रयोगः भवति वा न वा इति तु द्रष्टव्यम्। अथवा अन्यस्य कृते अपि पश्यतो हरः इति वक्तुं शक्नुमः। यः अस्माकं पुरतः एव सर्वं हरणं कृत्वा नयति, वयं तु पश्यन्तः एव भवामः, किमपि कर्तुम् एव न शक्नुमः, न च जानीमः एषः किं कुर्वन् वर्तते। अस्माकम् अनादरं कुर्वन् अथवा वञ्चन रूपम् अनादरं कृत्वा इत्यर्थः। समीचीनम्। एवञ्च तत्र षष्ठीचानादरे इति अस्य वाग्दिक्पश्यद्भ्यो युक्तिदण्डहरेषु इत्यस्य प्रयोगाः इमे अस्माभिः साधिताः।
एतावान् विशेषः अस्मिन् वार्तिके अस्ति। अतीव विशिष्टाः प्रयोगाः सन्ति एते। विद्वद्भिः विशिष्य कविभिः एते व्यवह्रियन्ते। अतः अवश्यं यद्यपि सर्वमपि विशिष्टमेव अस्ति, पाणिनीयं तु न त्याज्यं किञ्चन। वस्तुतः वार्तिककारेण यदुक्तं तदपि पाणिनीयमेव, भाष्यकारेण यदुक्तं तदपि पाणिनीयमेव। कुतः? यतः पाणिनीयं वचनमादाय खलु अयं सर्वोपि विचारः प्रवर्तते। पाणिनिः एव यदि षष्ठ्या आक्रोशे इत्यस्य आरम्भं न कुर्यात् तर्हि तस्य वचनस्य अनुसन्धानं कुर्वन्तः एते अग्रेपि न पश्यन्ति स्म। ऋषिद्वयं यदस्ति अग्रे, ताभ्यां तस्य वचनं पुरस्कृत्य एव तत्र विचारं कृतं खलु। षष्ठ्या आक्रोशे इति श्रुतवन्तः ते आदौ। ततः परं तत्र तत्र वाङ्मये ते योगबलेन वा स्वाध्यायबलेन वा दृष्टवन्तः यत् अन्यत्रापि षष्ठ्याः अलुक् दृश्यते, अतः तेषामपि अत्र वयं निवेशं कुर्मः। अतः वार्तिककारेण वार्तिकं लिखितं। तत्रापि किमपि सङ्गतिः असङ्गतिः वा अथवा विशिष्टः अर्थः वक्तव्यः सः तत्सर्वं भाष्यकारः कथयति यदि अपेक्षितं भवति। अतः सर्वमिदं पाणिनीयं भवतु। अतः विशिष्टाः इमे प्रयोगाः। वाचोयुक्तिः, दिशोदण्डः, पश्यतो हरः इत्यादयः भवतु। अग्रे गच्छामः। अग्रे इतोपि एकं वार्तिकं वर्तते। तद्वार्तिकं कथमस्ति इति चेत् तत् पश्यन्तु। आमुष्यायणामुष्यपुत्रिकामुष्यकुलिकेति च। पुनः पठामि। आमुष्यायणामुष्यपुत्रिकामुष्यकुलिकेति च इत्यस्ति वार्तिकम्। तत्र वार्तिकस्य पदच्छेदः द्रष्टव्यः। वार्तिके आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका आमुष्यकुलिका इति च। प्रायः अत्र भिन्नानि भिन्नानि पदानि सन्ति इति भाति मम। आमुष्यायण प्रयोगः कः साधनीयः अग्रे गत्वा? आमुष्यायणः इति। नैव आगच्छन्तु। आमुष्यायण द्वितीयः शब्दः वर्तते। आमुष्यपुत्रिका तृतीयः शब्दः भवति आमुष्यकुलिका इति। आमुष्यकुलिका इति च। एवं रीत्या वार्तिकं खलु पठितं। तर्हि अत्र केचन सन्देहाः मम उत्पन्नाः सन्ति भवद्भिः सह। ते सन्देहाः मया विचार्यन्ते। तेषां समाधानाय अपि वयं मिलित्वा एव प्रयत्नं कुर्मः। वार्तिकमस्ति पश्यन्तु। आमुष्यायणामुष्यपुत्रिकामुष्यकुलिकेति च इति किल। तत्र अहं पदत्रयं पश्यन्नस्मि। प्रथमं पदं वार्तिकस्य किम्? आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका इति। द्वितीयं पदम् इति। तृतीयं पदं च इति। एवं किल। तथा चेत् प्रथमं पदं यद् मया उक्तं किम्? आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका इत्यत्र कः विग्रहः, कः च समासः ज्ञातव्यः? चिन्तयामः। आमुष्यायणश्च आमुष्यपुत्रिका च आमुष्यकुलिका च। इतरेतरयोगद्वन्द्वः यदि आश्रितः तर्हि तु आमुष्यायणामुष्यपुत्रिकामुष्यकुलिकाः इति वक्तव्यं खलु। तथा चेत् आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका इति च इति पृथक्तया वक्तव्यं। नाम इति पदम् इति अव्ययं पृथक्तया वक्तव्यं। तर्हि गुणः न स्यात् खलु। एवं किल। यदि तु समाहारद्वन्द्वः आश्रयणीयः तर्हि तु कथं स्यात्? आमुष्यायणामुष्यपुत्रिकामुष्यकुलिकम् इति च। यथा समाहारद्वन्द्वे नपुंसकत्वम् एकत्वं च, तथापि अत्र यदि आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका इति एव तत्र समस्तपदं स्वीकर्तव्यं,
तत्र च अस्माभिः इतरेतरयोगद्वन्द्वः अपि स्वीकृतः यदि तर्हि नैव समाहारद्वन्द्वः यदि स्वीकृतः तर्हि समाहारद्वन्द्वे तत्र अस्माभिः नपुंसकत्वाभावः आर्षत्वात् अङ्गीकार्यः वा न वा आर्षत्वादेव तस्य नपुंसकत्वाभावः अङ्गीकर्तव्यः यथा ऊकालो झ्रस्वदीर्घप्लुतः तत्रापि आर्षत्वात् पुल्लिङ्गत्वमेव भवति समाहारद्वन्द्वे अतः तद्वदत्रापि चिन्तनीयमिति मम भाति। अथवा यदि समाहारद्वन्द्वमत्र स्वीकुर्वन्ति तर्हि एकवचनम् आर्षत्वात् स्वीकर्तव्यम् एषः विचारः ऊकालो झ्रस्व इत्यत्र विचार्यते। अतः अपदत्वं तु अस्य नाङ्गीकर्तव्यं कुतः ऋषिवचनं खलु। अथवा आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका एतस्य इति इत्यनेन सह समासः भवति वा? परन्तु इति इत्यनेन सह समासः कथं भवेत्? कः समासः आश्रयणीयः? इति तु अव्ययं वर्तते अतः तत्र अव्ययीभावापत्तिः स्यात्। अथवा अन्यः समासः अपि कः सङ्गतिः न भवेत् खलु। तत्पुरुषो वा द्वन्द्वो वा बहुव्रीहि वा। अतः आमुष्यायणामुष्यपुत्रिका पुनः वदामि आमुष्यायणामुष्यपुत्रिकामुष्यकुलिका इति पृथगेव पदं ग्राह्यम् इति मम भाति। तत्र च आर्षत्वात् साधुत्वं मन्तव्यं भवतु इति कश्चन विचारः मनसि आगतः अतः भवद्भिः सह चर्चितः श्रोतृभिः सह। भवतामपि अत्र काचित् विशिष्टा युक्तिः स्फुरेत् तर्हि भवन्तः कृपया अवश्यं मां सूचयितुं शक्नुवन्ति वैयक्तिकसम्पर्कद्वारा अपि भवतु। अस्तु अस्माभिः तु उदाहरणानि द्रष्टव्यानि सन्ति। कथयति व्याख्याता किं कथयन्नस्ति वार्तिकमिदम् अस्तु वार्तिकमिदं समीचीनं पठितम् उपरि नाम द्वयोः वार्तिकस्य एकमेव वार्तिकं कृत्वा उक्तवान् अस्ति ग्रन्थकारः। अतः कोष्ठकयोः भवन्तः सङ्ख्याद्वयं पश्यन्ति एका सङ्ख्या भिन्ना वर्तते अपरापि सङ्ख्या तत्र उक्ता वर्तते। अतः भाष्ये तु निश्चयेन एवं रीत्या वार्तिकमिदं न पठितम् इति तु स्पष्टम्। अतः भाष्ये अस्य वार्तिकस्य अस्माभिः स्वरूपं द्रष्टुं शक्यते। अतः सकृते एकवारम् अत्रैव भाष्यं पश्यामः ततः उत्पन्नः संशयः तत्र कदाचित् निवृत्तिं गच्छेत्। भाष्ये अहं पश्यन्नस्मि तत्र प्रथमं वार्तिकम् इत्थम् उक्तं यद्यपि तत्र एकमेव वार्तिकम् उक्तं वर्तते वार्तिकव्याख्यानावसरे अन्तः पृथक् वचनमपि कृतं वर्तते। तत्र एवं वर्तते षष्ठे आक्रोशे इत्यस्मिन्नेव सूत्रे आमुष्यायणामुष्यपुत्रिका इति शब्दद्वयस्य विषये आदौ उक्तं। तर्हि तत्रापि आमुष्यायणामुष्यपुत्रिका इत्यत्रापि अस्माभिः एवं रीत्या एव सङ्गतिः कर्तव्या भाष्ये अपि। नाम इतरेतरयोगद्वन्द्वः यदि अस्ति तर्हि तत्र एकवचनम् आर्षत्वात् समाहारद्वन्द्वः यदि अस्ति तर्हि तत्र स्त्रीलिङ्गत्वम् आर्षत्वात्। ततः अग्रे किं कथयति भाष्यकारः आमुष्यायणामुष्यपुत्रिकेत्युपसङ्ख्यानं कर्तव्यम् आमुष्यायणः अमुष्यपुत्रिका अमुष्यकुलिकेति च इति वक्तव्यम् अमुष्यकुलिका इति वदति। तर्हि सम्यक् भाष्येपि एवमेव अस्ति। अतः भाष्यानुसारं तत्र अर्थं पुरस्कृत्य अस्माभिः अत्रापि तत्र एवमेव सङ्गतिः कर्तव्या इतरेतरयोगद्वन्द्वो वा समाहारो वा इति भवतु नाम। अस्तु अयं तु कश्चन तत्र पदविभागसन्दर्भे विचारः यः अस्माभिः नाम विग्रहविषयकः विचारः यः अस्माभिः क्रियते तत्सन्दर्भे अत्र चर्चा कृता तावदेव। अग्रे अत्र अस्माभिः उदाहरणानि द्रष्टव्यानि वर्तन्ते। प्रथमम् उदाहरणमत्र वयं द्रक्ष्यामः आमुष्यायणः इति पुल्लिङ्गे भवति तदुदाहरणं। द्वितीयम् उदाहरणम् अस्माभिः साधनीयम् आमुष्यपुत्रिका इति
तृतीयञ्च उदाहरणम् आमुष्यकुलिका इति उदाहरणत्रयं द्रष्टव्यं वर्तते। भवतु, व्याख्याता किं कथयन्नस्ति तत् पश्यामः। अस्तु, वार्तिकमिदम् एते निपात्यन्ते इति तु अस्माभिः पठितमेव। उदाहरणे प्रविशति। अमुष्येति मूले पश्यन्तु किमुक्तम्। अमुष्य अपत्यम् अमुष्यायणः इति। अमुष्य इति प्रयोगः क्व सिद्ध्यति भवन्तः जानीयुः। अमुष्य इति प्रयोगः अदस् इति शब्दस्य षष्ठीविभक्तेः एकवचने भवति। अदस् इति शब्दः भवति। अदसोऽसे अर्दादुदोमः इत्यादीनां सूत्राणां प्रवृत्या भवन्तः शब्दाधिकारे एतत् सर्वं पठित्वा आगतवन्तः एव स्युः इति अहं भावयामि। भवतु, शब्दाधिकारे सूक्ष्मतया नापि पठितं, साक्षात् समासप्रकरणमेव भवन्तः पठन्तः सन्ति, तथापि भवतां स्पष्टता भविष्यति, चिन्ता मास्तु। अथवा रिक्ते काले अदस् शब्दस्य रूपाणां किञ्चित् तत्र दर्शनं कृत्वापि भवन्तः एतं विचारं पठन्ति चेत् इतोपि स्पष्टता भवति। अथवा सामान्यतया अदस् शब्दस्य त्रिषु लिङ्गेषु कानि कानि रूपाणि कथं भवन्ति इति भवन्तः यदि सामान्यं परिचयम् आवहन्ति तर्हि अत्र स्पष्टता निश्चयेन भवितुम् अर्हति, नास्ति तत्र संशयः। भवतु, तर्हि तत्र अमुष्य अपत्यं, यथा रामस्य अपत्यम् इति वदामः खलु, तद्वदेव अत्रापि षष्ठी वर्तते। अमुष्य इति अदस् शब्दः एतद् इति शब्दस्य अर्थे उपयुज्यते खलु। अदस् शब्दः तस्य षष्ठ्यन्तम्। अमुष्य अर्थात् एतस्य इत्यर्थः। अमुष्य अपत्यम् आमुष्यायणः इति भवति। समीचीनं। तत्र व्याख्याता पश्यन्तु किं कथयन्नस्ति। अमुष्य अपत्यम् इत्यर्थे नडादिभ्यः फक् इति फकी, नाम नडादिभ्यः फक् इत्यनेन तत्र अपत्यार्थे फक् इति प्रत्ययः क्रियते। कस्मात्? अमुष्य इत्यस्मात् षष्ठ्यन्तात्। समीचीनं। तर्हि कथं तत्र, नाम फक् इति तद्धितप्रत्ययः वर्तते, अतः तद्धितप्रक्रियया एव अत्र आरम्भः कर्तव्यः भवति। अतः कथमत्र प्रक्रिया आरब्धव्या? अदस् मूलशब्दः कः भवति? अदस्, तस्मात् ङस् प्रत्ययः। अदस् ङस्, ततः षष्ठ्यन्तात् अस्मात् नडादिभ्यः फक् इत्यनेन सूत्रेण फक् प्रत्ययः क्रियते। अदस् ङस् फक्, फकः किम् अवशिष्यते? फ अवशिष्यते। तस्य स्थाने स्त्रीप्रत्ययप्रकरणे अस्माभिः सूत्रं पठितमासीत्। आयने ईनि यः फडखजघां प्रत्ययादीनां, तेन सूत्रेण फ स्थाने आयन् इति आदेशः भवति। फकारोत्तरवर्ति अकारस्तु तथैव तिष्ठति। केवलस्य व्यञ्जनभूतस्य फ इत्यस्य स्थाने आयन् इति आदेशः। का स्थितिः जायते? अदस् ङस् आयन् अदस् ङस् आयन इति सिद्ध्यति। समीचीनम्। इदानीम् अदस् ङस् आयन इत्यवस्थायां तत्र तद्धितान्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा अस्ति एव खलु एतावतः समुदायस्य। कस्य? अदस् ङस् आयन् इत्यस्य। अतः प्रातिपदिकत्वात् सुबोधातुप्रातिपदिकयोः इत्यनेन सूत्रेण अत्र सुब् लुक् प्राप्यते। नाम अदस् इत्यस्मात् विहितः यः सुप् ङस् इति, तस्य ङसः लुक् अत्र प्राप्तः भवति। परन्तु आमुष्यायणामुष्यपुत्रिका मुष्यकुलिकेति च इत्यनेन वार्तिकेन अथवा अस्मिन् वार्तिके आमुष्यायण इति शब्दनिपातनवशात् अत्र षष्ठ्याः लुक् न भवति, अपि तु अलुगेव भवति। समीचीनम्। अतः अलुकि सति तत्र अमुष्य इत्येव सिद्ध्यति। अमुष्य आयन इति सिद्ध्यति। आयन इति कित् अस्ति खलु, यतः फकः स्थाने आयन् कृतः वर्तते, अतः किद्धर्मः तत्र वर्तते इति कृत्वा किति परतः किति च इत्यनेन आदिवृद्धिः भवति। अर्थात् तत्र
अदस् इत्यस्य शब्दस्य अकारस्य स्थाने आ इति भवति। अतः आ तत्र अदस् ङस् इति आसीत् खलु, अतः ङसः स्थाने स्य इति आदेशः भवति। अदस् स्य, तत्रापि ततः तत्र आदिवृद्धिः जाता। आदस् स्य, तत्र अदस् इत्यत्र यः सकारः वर्तते तस्य त्यदादिनामः इत्यनेन अत्वं भवति। आदस्य अत्व नाम अत्व नाम अदस् इत्यस्य सकारस्य अकारानन्तरं का स्थितिः लभ्यते, आदिवृद्धिः अपि जाता वर्तते। आदस्य अतो गुणैत्यनेन पररूपं भवति, अर्थात् द्वयोः अकारयोः स्थाने पररूपत्वेन अ एव लभ्यते। अतः आदस्य, टिप्पणीपुस्तिकां लेखनीं च स्वीकृत्य लिखन्तः भवन्तु, तदा स्पष्टता भवति। आदस्य, आदस्य आयन इति भवति, एवं किल। ततः परे ततः अग्रे शब्दाधिकारे पठितं सूत्रं यदस्माभिः अदुसोसेर्दादुदोमः, तेन सूत्रेण आदस्य इति यद् वर्तते तस्य नाम अकारस्य स्थाने उकारः भवति। नाम दकारोत्तरवर्ती यः अकारः अस्ति तस्य स्थाने उकारः भवति। का स्थितिः जायते, आदुस्य आयन, समीचीनं। तेनैव सूत्रेण दकारस्य स्थाने मकारादेशः अपि भवति। आमुस्य आयन, आमुस्य आयन इत्यवस्थायां तत्र षत्वं भवति, सकारस्य स्थाने षकारः भवति। अतः तत्र आदेशप्रत्ययोः इत्यनेन, अतः आमुष्य आयन, आमुष्य आयन इत्यवस्थायां यस्येति च इत्यनेन सूत्रेण आमुष्य इत्यत्र यकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। आमुष्य आयन मेलनेन आमुष्यायन इति सिद्ध्यति। आमुष्यायन इत्यवस्थायां तत्र अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन सूत्रेण नकारस्य स्थाने णकारः भवति। यतः एकमेव इदं समग्रमपि पदम् अखण्डं पदम्, अतः आमुष्यायण इति सिद्ध्यति। पुनः सुप्रत्ययः आयाति, सुप्रत्यये सति सस्यऋत्वविसर्गे सति आमुष्यायणः इति प्रयोगस्य सिद्धिर्जायते। एवं च अस्य वार्तिकस्य एकम् उदाहरणम् अस्माभिः पठितम्, आमुष्यायणः इति। आमुष्यायणः आहत्य कः अर्थः, तस्य अपत्यम् इत्येव अर्थः। यतः अमुष्य इत्यस्य अर्थः एतस्य, एतस्य, तस्य न एतस्य इति, एतस्य इति अर्थः भवति अमुष्य इत्यस्य। अतः एतस्य इत्यस्मिन् अर्थे अमुष्यशब्दात् एवं रीत्या तत्र षष्ठ्याः अलुक् अत्र आमुष्यायण इति शब्दस्य निपातनवशात् ज्ञातव्यः, आमुष्यायण इति सिद्ध्यति। अत्र अन्यद् यद् उदाहरणद्वयम् अस्ति तदुदाहरणद्वयं वयम् अग्रिमपाठे द्रक्ष्यामः। अद्य तावत् अत्रैव पाठस्य परिसमाप्तिः भवति। मङ्गलं भवति। एवञ्च अस्माकं नवमः पाठः एषः अलुक् समासप्रकरणस्य समाप्तिं प्रति गच्छति। अग्रिमः दशमः पाठः पठिष्यते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।